अथ श्रीमाधवतीर्थस्तोत्रम्। अगणितगुणपूर्णं कमलजनुतपादपङ्कजद्वन्द्वम् भैष्मीसत्यायुक्तं वन्दे श्रीकृष्णविठ्ठलं देवम्। श्रीशुक्लयजुर्वेदं लब्ध्वा भानोस्तपोनिमित्तेन यो ह्यस्माकमुद्धर्तारं वन्दे श्रीयाज्ञवल्क्यार्यम्। व्यासः पराशरमुनौ पितरिस्थितेऽपि साक्षात् स्वयं मधुहरोऽपि यमेव वव्रे। आचार्यमद्भुतगुणोत्कर्षविराजमानं तं याज्ञवल्क्यमुनिवर्यमहं नमामि। यस्यागण्यगुणाश्मकान्त्युपहतो विद्यान्धकारोऽखिलो जन्मस्थे मलयादिसर्वजगतो यद्वाञ्छया नित्यशः तत्पादाब्जपरागसेवनरतो ज्ञानेन पूर्णो नघो मध्वाख्यो मुनिपुङ्गवः स्वयशसा दिङ्मण्डलं व्याप्तवान्। तद्धस्तकञ्जोद्भववामनार्यः श्रीकृष्णपादाम्बुजराजहंसः रेजेतरां माध्वमतं प्रसार्य श्रीराजताद्रौ निजशिष्ययुक्तः। तद्वामनार्ययतिवर्यपरम्परायां लक्ष्मीमनोहर इति प्रथितः प्रजज्ञे। श्रीविष्णुभक्तिभरितान्यतिनश्च तस्मात् सन्न्यासमादरभराज्जगृहेऽग्रशाखी। पूर्णानन्दगुरोः पदाम्बुजयुगं श्रीयाज्ञवल्क्यस्य च संसेव्यामिततेजसा निजयशो दिक्षु प्रसार्यामलम्। श्रीमन्माधवतीर्थ इत्यभिधिया लेभे प्रसिद्धिं यतिः स्वान्ते वासि च येष्टदो मम गुरुर्निःश्रेयसायास्त्वसौ। गोपालकृष्णपदपङ्कजसद्विरेफः श्रीयाज्ञवल्क्यगुरुवर्यकुलप्रदीपः श्रीपूर्णबोधसमयोदधितारकापः शुद्धिं करोतु मनसो मम भिक्षुरूपः। विष्णुसर्वोत्तमज्ञानं वितन्वन् भक्तिसंयुतः छात्राणामन्यथा ज्ञानं नाशयन्यतिपुङ्गवः। असौ माधवतीर्थार्यो मध्वशास्त्रविशारदः स्वशाखोचितकर्मोऽज्ञो दद्यान्मे मङ्गलां धियम्। विष्णुसर्वोत्तमज्ञानी विठ्ठलासक्तमानसः सन्न्यासाचारदक्षोऽसौ सदा धर्मपरायणः। सर्वविद्याप्रवीणश्च मध्वशास्त्रार्थकोविदः शास्त्रार्थं बोधयामास कण्वान्ते वासिनां मुदा। अपेक्षितप्रदाने तु दिविजद्रुमसन्निभः एवं भूतो माधवार्यः सदास्तु शरणं गुरुः। ॐ नमो माधवार्यायेत्यष्टवर्णसमन्वितं मन्त्रं भक्त्या हि जपतः इष्टसिद्धिर्भवेद्ध्रुवम्। जपन्नष्टोत्तरशतमर्चयन् परमादरात् दिनेषु पर्वपुण्येषु लभते फलमुत्तमम्। श्रीमाधवार्यगुरुपादयुगं नमामि श्रीमाधवार्यगुरुपादयुगं भजामि श्रीमाधवार्यगुरुपादयुगं स्मरामि श्रीमाधवार्यचरणौ हृदि भावयामि। श्रीशाङ्घ्रिलीनमनसे यतिधर्मरताय च
माधवार्याय गुरवे नमो वैराग्यशालिने। श्रीमन्माधवतीर्थराड्गुरुवरं भक्त्या स्मरेद्यः सदा नित्यं तद्वरपादपङ्कजयुगं चाभ्यर्चयेदञ्जसा। आयुष्कीर्तिचिदोधिका गुरुकृपापाङ्गात् स्युरेवामलाः। दिव्यं स्तोत्रमिदं पठेन्न हि भवेत् तस्या सुखं किञ्चन। इति श्रीमाधवार्यस्य गुरोस्तोत्रमनुत्तमम्। तस्य प्रसादाल्लभते पठन् फलमभीप्सितम्। ॐ नमो माधवार्याय नमः। माकारो ज्ञानदाता च धकारो धनदायकः। वकारो वायुसेवी च तकारस्तापवर्जितः। ठकारो रक्षणासक्तो यकारो यज्ञसेवकः। नकारो नाम संकीर्तिमश्चन्द्रमसमं वपुः। एतं मन्त्रं भानुवारे ह्यष्टोत्तरशतं जपेत्। त्रिवर्गं समवाप्नोति माधवार्यप्रसादतः। इति श्रीमाधवतीर्थस्तोत्रम्। अथ श्रीमाधवतीर्थस्तोत्रम्। अगणितगुणपूर्णं कमलजनुतपादपङ्कजद्वन्द्वम् भैष्मीसत्यायुक्तं वन्दे श्रीकृष्णविठ्ठलं देवम्। श्रीशुक्लयजुर्वेदं लब्ध्वा भानोस्तपोनिमित्तेन यो ह्यस्माकमुद्धर्तारं वन्दे श्रीयाज्ञवल्क्यार्यम्। व्यासः पराशरमुनौ पितरिस्थितेऽपि साक्षात् स्वयं मधुहरोऽपि यमेव वव्रे। आचार्यमद्भुतगुणोत्कर्षविराजमानम् तं याज्ञवल्क्यमुनिवर्यमहं नमामि। यस्यागण्यगुणाश्मकान्त्युपहतो विद्यान्धकारोऽखिलो जन्मस्थे मलयादिसर्वजगतो यद्वाञ्छया नित्यशः। तत्पादाब्जपरागसेवनरतो ज्ञानेन पूर्णो नघो मध्वाख्यो मुनिपुङ्गवः स्वयशसा दिङ्मण्डलं व्याप्तवान्। तद्धस्तकञ्जोद्भववामनार्यः श्रीकृष्णपादाम्बुजराजहंसः। रेजेतरां माध्वमतं प्रसार्य श्रीराजताद्रौ निजशिष्ययुक्तः। तद्वामनार्ययतिवर्यपरम्परायां लक्ष्मीमनोहर इति प्रथितः प्रजज्ञे। श्रीविष्णुभक्तिभरितान्यतिनश्च तस्मात् सन्न्यासमादरभराज्जगृहेऽग्रशाखी। पूर्णानन्दगुरोः पदाम्बुजयुगं श्रीयाज्ञवल्क्यस्य च संसेव्यामिततेजसा निजयशो दिक्षु प्रसार्यामलम्। श्रीमन्माधवतीर्थ इत्यभिधिया लेभे प्रसिद्धिं यतिः। स्वान्ते वासि च येष्टदो मम गुरुर्निःश्रेयसायास्त्वसौ। गोपालकृष्णपदपङ्कजसद्विरेफः श्रीयाज्ञवल्क्यगुरुवर्यकुलप्रदीपः। श्री